करिए शुरुआत। हाँ गई काले आपने द्वितीया विभक्ति कर्म कर्मणि द्वितीया अष्टाध्याय में जोईशु। अभ्यास 104 यानी चत्वारि अधिकम एकशतम। द्वितीयः स्तबकः द्वितीयः स्तबकः। ક્રિયાપદ એક નવું આવે છે, ક્રિયાપદ એક નવું આવે છે। વર્તમાન કાલે વિશેષ ક્રિયાપદાની, વર્તમાન કાળમાં વિશેષ ક્રિયાપદાની, વિશેષ ક્રિયાપદો શરૂ થયા છે। હવે વિશેષ ક્રિયાપદો, વિશેષમાં રૂપો પણ કંઈક જુદા થશે, આપણે અષ્ટાધ્યાયમાં જોઈશું। અહીંયા ખાલી સીધા રૂપો ધ્યાનમાં રાખીશું, રૂપો એટલે સીધા યાદ રાખવાના થશે। અગ્રે નિર્દિષ્ટાનામ, અરે અગ્રે નિર્દિષ્ટાયામ મંજુષાયામ દત્તાનામ ક્રિયાપદાનામ આધારેણ રિક્તસ્થાનાની પૂરયંતુ વદંતુ। अधो निर्दिष्ट मंजूषा में प्रदत्त क्रियाओं के आधार पर रिक्त स्थानों की पूर्ति कीजिए, बोलिए। अब अहियाँ क्रियापदों जे छे 28 वाक्यों छे, 28 वाक्यों छे। ए 28 वाक्यों में बे बे एक अहियाँ लख्यू छे जानाति, जानाति लख्यू छे। જાણું છું, જાણે છે, જાણે છે સહ જાણાતી, તે જાણે છે જાણાતી। એમાં ધાતુ કયો રહેલો છે અને કયા કેવા રૂપો થાય છે વર્તમાને લટના, વર્તમાન કાળના અને પરસ્મય પદના, કયા ધાતુના? તો કે જ્ઞા ધાતુ, જ્ઞા ધાતુ। અધોલિખિતાની રૂપાણી સમ્યક સ્મરણીયાની, અધોલિખિત રૂપો કા અચ્છી તરહ સ્મરણ કીજીએ। આ 9 રૂપો છે જ્ઞા ધાતુના, વર્તમાને લટના છે। તીતઃ અંતિ ને સીથ અથન મેવઃ મઃ, જ્ઞા ધાતુના રૂપો આવા થાય છે। તો આ જ્ઞા ધાતુનો પ્રયોગ આપણે કરવાનો છે ઉપર 28 એ 28માં, જે રીતે આ કોઈ પણ રૂપ લાગુ પડે તેનો પ્રયોગ કરવાનો છે। એ પ્રયોગ કરતા પહેલા આ રૂપો જાણી લઈએ। જ્ઞા ધાતુ હો, ધાતુ છે જ્ઞા, ધાતુ હો રૂપાણી, પણ કયા વર્તમાને લટના, વર્તમાન કાળના પરસ્મય પદના। પ્રથમ પુરુષ એકવચન જાનાતી, મધ્યમ પુરુષ એકવચન જાનાસી, उत्तम पुरुष जानामि, प्रथम पुरुष जानाति, मध्यम पुरुष जानासि, उत्तम पुरुष जानामि। कया गण वगैरह चर्चा नहीं करी। अहीं द्विवचन बदलाई जाय छे, जानीतः जानीथः जानीवः, जानी दीर्घई, अहीं आ, अहीं दरेक में आ छे, ती सीमी तो आपणे जाणीए छे, પણ જ્ઞાન ઉત્થઈ જાય છે એ ટૂંક સમયમાં આ ધાતુ આવવાનો છે આપણે, પેલામાં પણ કેવી રીતે પરિવર્તન, જ્ઞાન જ્યાં શું થઈ, જ્યાં કેમ થઈ જાય છે વગેરે, ત્યાં અષ્ટાધ્યાયમાં જોઈશું, અહીંયા નહીં જોઈએ। તો જાનીતઃ જાનીથઃ અને જાનીવઃ દીર્ઘી કારણ થઈ ગયું, એનું કારણ ત્યાં જાણીશું। જાનંતી બહુવચન, બહુવચનમ જાનંતી, બાકી બધું જાનીથ જાનીમઃ, જાનાતિ જાનીતઃ જાનંતિ, જાનાસિ
जानासि, जानी था, जानी था, जानामी, जानी वह, जानी मह, निदीर्घ, जानंती शिवाय। पांचवा, याद रही जैसे रूपो ज्ञा धातुना, जानाति, जानीतः, जानन्ति, जानासि, जानीथः, जानीथ, जानामि, जानीवः, जानीमः। ना याद रहे तो लखी लेजो, या तमारा मोबाइल में स्क्रीनशॉट लई शकाय छे, लखवू ना होय तो। बराबर छे। अने आनो प्रयोग क्या करवानो छे? आ 28 वाक्योमा करवानो छे। उदाहरणम्, वयम्, वयम्, अहम्, आवाम, वयम्। उत्तम पुरुष बहुवचन, उत्तम पुरुष बहुवचने वयम् जानीमः, वयम् जानीमः। હું પછી રૂપો તમને નહીં બતાવું, આટલું જ બતાવીશ, કારણ કે આપણે રૂપો તૈયાર કરી લીધા છે, કે નહીં કર્યા? કરી લીધા છે ને પીના? હા સર. પહેલા એકલા રૂપો બોલી લઈએ, પછી વાક્યોમાં આવીશું, બરાબર છે? હા સર. પીના, સર ડાયરેક્ટ બોલું કે સહ જાનાતી ચાલશે ડાયરેક્ટ? જાનાતી જાનીતહ જાનંતી જાનાસી જાનીથહ જાનીથ જાનામી જાનીવહ જાનીમહ. હવે તદનો પ્રયોગ પુલ્લિંગમાં કરીએ તો પીના શું સર? સહ સહ તદ સહ જાનાતિ તૌ જાનીતઃ તે જાનંતિ ત્વમ જાનાસી યુવામ જાનીથઃ યુયમ જાનીથઃ અહમ જાનામી આવામ જાનીવઃ વયમ જાનીમઃ. બરાબર છે। જિજ્ઞાસા, જ્ઞા ધાતુના રૂપો, જી મહોદય. વદતુ। જાની જાનતી જાનીતહ જાની જાનંતી જાનાસી જાનીતહ જાન જાનીથ જાનામી જાનીવહ જાનીમહ. ફરી જાનાતી જાનીતહ જાની જાનંતી પછી જાનાસી જાની વહ અરે જાની થહ જાની થ જાનામી જાની વહ જાની મહ. વિના હા સર. વયમ જાની મહ તે બાલકાહ ન જાનંતી કિમ યુયમ જાની થ ભવતી કિમ કિમ જાનાતી ભવત્યહ જાનંતી વા આવામ ન જાની વહ એતે બાલિકે જાનંતી ના એતે બાલિકે જાનીતહ એતે બાલકાહ જાનંતી એક, હા બરાબર, બાલિકાહ જાનંતી બાલકૌ જાનીતઃ રમા જાનાતિ મોહનઃ જાનાતિ યુવામ જાનીથઃ ભવાન જાનાતિ વયમ કિંચિત અપિ ન જાનીમઃ એતે બાલકાહ સર્વમ જાનંતિ તાહા બાલિકાહ અપિ સર્વમ જાનંતિ ભવત્યૌ કિમ જાનીતઃ એષા મામ જાનાતિ ત્વમ તાન જાનાસી ત્વમ અસ્માન ન જાનાસી વયમ યુષ્માન જાનીમઃ ભવત્યૌ જાનીતઃ એતાહા તાન જાનંતિ વયમ ત્વામ
जानीमः। सा मां सम्यक् जानाति। किं भवन्तः अस्मान् जानन्ति। तौ ताम जानीतः। भवती हाँ, वयम जानीमः ते बालकाः न जानन्ति किं यूयं जानीथ। किं यूयं जानीथ भवती किं किं जानाति। भवत्यः जानाति वा भवत्यः जानन्ति वा आवां न जानीवः। एते बालिके जानीथ एते बालिके जान एते बालिके जानीथ जानी हह के तह जानीतः। एते बालके जानीतः। एते बालकाः जानन्ति। बालिकाः जानन्ति। बालकौ जानीतः। रमा जानाति। मोहनः जानाति। युवां जानीमः। अरे काम जानीतः। युवां जानीतः। भवान् जानाति। वयं किञ्चित् अपि न जानीमः। एते बालकाः सर्वं जानन्ति। ताः बालकाः अपि सर्वं जानन्ति। ताहा ताः बालिकाः अपि सर्वं जानन्ति। भवत्यौ किं जानीतः। एषा मां जानाति। त्वं तान् जानासि। त्वम् अस्मान् न जानासि। वयं युष्मान् वयम युष्मान न जानीमः। न क्या थी आयो वयं युष्मान् जानीमः। भवत्यौ जानीतः। एताः तान् जानन्ति। वयं त्वां जानीमः। सा मां सम्यक् जानाति। किं भवन्तः अस्मान् किं भवन्तः अस्मान् जानन्ति। से उच्चु नहीं थी। तौ ताम जानीतः। जिज्ञासा जी महोदय। वयं जानीमः। ते बालकाः न जानन्ति। किं यूयं जानीतः। भवती किं किं जानन्ति। भवत्यः भवती किं किं जानति सॉरी भवती किं किं जानति। परी भवती भवती किं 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 जानाति। भवत्यः जानन्ति वा। सर्वस्य आवां न जानीवः। एते बालिके जानन् जानन् जानीतः। एते बालकाः जानन्ति। बालकाः सर बालकाः जानीतः। बालकौ जानाति। रमा जानाति। मोहनः जानाति। युवां जानन् जानीवः। भवान् जानाति।
सर पछी नहीं स्किन थी। वयम किंचित अपि न जानी मह एते बालकाः सर्व जानन्ति ताहा बाल एते बाल कहा एते बालकाः सर्व सर्व छे सर्व सर्वम सॉरी सर्वं जानन्ति ताहा बालिकाः अपि सर्वं ताहा बालिकाः अपि सर्वं जानन्ति भवत्यौ किं जानीतः छे एषा माम जानाति त्वं तान् जानासि त्वम् अस्मान् न जानासि वयम् उस्मान् जानीमः भवत्य अयम वयं युष्मान् हाँ युष्मान् जानीमः भवत्यौ जानीतः एताः तान् जानन्ति एताहा एताः नम आखो छे तान तान एताः तान जानीतः परी परी एताः तान जानीतः परी एताः जानन्ति सब एम बहुवचन नहीं थे। जानन्ति वयम त्वां जानन्ति जानी मोह आवसी वयम एटले जानी मोह सा माम सम्यक जानी मोह ताम सा माम जानन्ति जानन जानाति आवसी सा माम सम्यक जानाति किम भवत्यः अस्मान् जानन्ति अरे किम किम भवत्यः अरे अस्मान् अरे किम भवत भवंतः तो है भवंतः अच्छी अस्मान् जानन्ति अगर तौ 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 ताम जानन्ति तौ ताम सु आवसे जानन्ति तौ छे तौ तो जान तौ है तो शू तो जानी तो आवश्य सर हाँ तो पछी क्या मगज जतू रहे छे दक्षा हाँ सर वयम जानी मह ते बालकाः जानन्ति किम यूयम ते बाल कहा न जानन्ति ना नथी बोले सर भूख लगी छे पचवा ना सर आयु तो क्या गल ते बालका न जानन्ति किम किम यूयम जानीतः यूयम जानीतः यूयम जानीतः भवति किम किम जाने जानाति भवत्यः जानाति वा भवत्यः जानन्ति वा भवत्यः भवत्यः जानाति वा न भवत्यः एक वचन है द्विवचन है वा बहुवचन है भवत्यः बहुवचन तर्हि तर्हि जानन्ति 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 भवत्यः भवत्यः जानन्ति वा आवाम न आवाम न न जानी वह एते बालके
एते बालिके। बालिके जानीतः एते बालकाः जानन्ति। हाँ, जानन्ति बालिकाः बालिकाः जानाति बालिकाः। जानन्ति बालकौ जानीतः रमा जानाति मोहनः जानाति युवां जानीतः युवाम जानीतः ज्ञानी। युवां जानीतः भवान् जानाति वयं किञ्चित् अपि न वयं किञ्चित् अपि न जानीमः सर हाँ, उत्तमम्। एते बालकाः सर्वं जानन्ति अग्रे ताहा बालकाः अपि सर्वं आहा। ताहा बालिकाः अपि सर्वं जानन्ति जानन्ति भवत्यौ किं जानीतः भवत्यौ किम्? जानीतः न भवत्यौ आवश्यक भवत्यौ पुरुष कयो छे? विभक्ति कई छे? विभक्ति नथी भवती भवत्यौ भवत्यः। हवे कयु वचन थयु? द्विवचन द्विवचन में प्रथम पुरुष, द्विवचने किम भवति? हैं? जानाति पछी शू थाय? पछी जानाति जानीतः जानीतः। जानीतः भवत्यौ किं जानीतः एषा मां जानाति त्वं त्वं तान। तान जानासि त्वम् अस्मान् न जानासि वयं युष्मान् जानीमः भवत्यौ जानीतः भवत्यौ ऊपर 18 क्रमे शू थयु तू? जानीतः हाँ, तो अहीं बदलाई जाए पाछू। ना सर भवत्यो जानीतः एताहा तान सर स्वाप से एताहा एसा एते एताहा। एताहा तान जानाति जानन्ति बहुवचन। जानन्ति वयं त्वां जानीमः सा मां सम्यक् जानाति किं भवन्तः अस्मान् जानन्ति तौ तां जानीतः तो ताम जानी। तः
રક્ષા હા સર. એ રૂપો જોઈ લો, બોલો આ રૂપો બોલો, રૂપો દેખાય છે. પ્રથમ પુરુષ જાનાતિ જાનીતઃ જાનંતિ, મધ્યમ પુરુષ જાનાસી જાનીતઃ જાનીથ, ઉત્તમ પુરુષ જાનામી જાનીવઃ જાનીમઃ. હવે બોલી જાઓ, એમને એમ જાનાતી બોલી જાઓ. જાનાતિ જાનીતઃ જાનંતિ, આગળ બોલો. મધ્યમ પુરુષ જાનાસી જાનીથ જાનીથ, જાનામી જાનીવઃ જાનીમઃ. આ જે વયમ છે હા સર. એ કોનું રૂપ છે? નહીં જાનીમઃ એ નહીં બોલું, આ વયમ. ઉત્તમ પુરુષ, આ વયમ છે શું? પુરુષ અહીંયા ઉત્તમ પુરુષ બહુવચન. પુરુષ ક્રિયાપદમાં આવશે, પુરુષ ક્રિયાપદમાં આવશે. આ વયમ છે શું? વયમ છે, નામ છે કે સર્વનામ છે કે ક્રિયાપદ છે કે? નથી ખબર પડતી. ના બતાવો, સર્વનામ વયમ, સર્વનામ કોને કહેવાય? નામની બદલે જે વપરાય છે એને સર્વનામ કહેવામાં આવે છે. રક્ષા બરાબર સાંભળજે, હા સર. અહીંયા કયું સર્વનામ થયું હવે? નામને બદલે જેને વાપરવામાં આવે છે એ સર્વનામ. પીના કયું સર્વનામ છે? ઉત્તમ પુરુષ બહુવચનનું વયમ. સર્વ પુરુષ ક્યાંથી આવે પાછો? સર્વનામ તો નામમાં આવી ગયું, નામની જગ્યાએ વપરાય તો સંજ્ઞા થઈ, પણ આ વયમમાં કયું સર્વનામ છે? વયમ સર્વનામ કયું છે મૂળ? અચ્છા અહીંયા એકવચન દ્વિવચન શું થાય? આ તો બહુવચનનું છે. પીના હા સર. અહીંયા વયમ જે છે એ તો બહુવચન છે, વિભક્તિ, સમજાય. વિભક્તિ પ્રથમા વિભક્તિ બહુવચન છે, તો હા એકવચન દ્વિવચન શું? સર, અહમ આવામ વયમ જે અસમાન છે એનું રૂપ છે ને. છોડો, આ વયમ જે છે, વયમ શું છે? વયમ સર્વનામ છે. હા સર્વનામ છે, બરાબર છે, ત્યાં સુધી બરાબર છે. અને રૂપ કયું થયું વયમ? ઉત્તમ પુરુષ બહુવચન. અરે પુરુષ તમે છોડો, પુરુષ છોડો પહેલા. આ છે સર્વનામનું છે, સર્વનામ પુરુષ ક્યાં થાય? ક્રિયાપદ હોય ત્યાં થાય. જાની મહામાં, પ્રથમા વિભક્તિ બહુવચન. હા એમ હું પૂછી રહ્યો છું. હા સર. અને એકવચન દ્વિવચન શું? અહમ આવામ વયમ અહમ આવામ વચન. વયમ, હા સાંભળજો બરાબર, ધ્યાન રાખો. પણ એ અહમ આવામ વયમ કોના રૂપો છે? કયા સર્વનામના રૂપો છે? કેસર કોઈ નહીં ના, ના લખી લો બધાએ. અસ્મદ સર્વનામ. કઈ સર્વનામ? સર. હા સર. અસ્મદ અને યુસ્મદ. અસ્મદ હોય તો વમ ત્વમ યુવામ યુયમ. યુયમ તમે વાપરો છો અને ખબર નહીં, નહીં વાપરતા તો આમ આવે છે ને બધે, તો આમ આવે છે. હા તો હવે ખબર પડશે, અસ્મદ સર્વનામનું પ્રથમા વિભક્તિ આ બહુવચન છે, અને એક વચનમાં અહમ એટલે હું, આવમ એટલે અમે બે, અને વયમ એટલે અમે બધા. મી વહ મહ જાની મહ. વિના આગળ સ્પષ્ટતા કરો. નંબર બે. હા સર. તે બાલકાહ ન તે સહતૌતે બહુવચનમાં જે પ્રથમા વિભક્તિ બહુવચનનું છે તે બાલકાહ ન જાનંતી.
अच्छा, ते कोनु रूप छे? ते प्रथमा बहुवचन पुल्लिंग मां छे, पण ये तदनु छे, तदनु। तदनु छे, तदनु हाँ पुल्लिंगा सहतौ ते। ते બાકીના ધ્યાન રાખજો બરાબર, આગળ બધું આવી ગયું છે। તહ તૌ તે, એ તદનું પુલ્લિંગમાં પ્રથમા વિભક્તિ બહુવચન છે। એકવચન સહ, દ્વિવચન તૌ, તૌ પણ ક્યાંક છે, અને તે સહ તૌ તે, અને સ્ત્રીલિંગ હોય તો साते ताहा પુષ્કલિંગ હોય તો તત્તે તાની। રક્ષા। હા સર, ખબર પડે છે ના? ખબર પડે લખી લેજો, હા સર, કિના ત્રીજા નંબરમાં। કિમ યુયમ જાની થ, યુયમ છે એ યુષ્મદનું પ્રથમા બહુવચનનું રૂપ છે, એટલે જાની થ વ્યક્તિ બોલો એટલે ખબર પડે, નહીં તો પાછા પુરુષમાં જતા રહેશે। પ્રથમા વિભક્તિ બહુવચનનું રૂપ છે અનુ યુષ્મદનું। અને કિમ એ કિમ એ શું અવ્યય છે સર? પ્રશ્નાર્થ છે। ઓકે, પ્રશ્ન ભવતી ચોથા નંબરે કિમ કિમ જાનાતી, ભવતી એ સ્ત્રીલિંગ છે એટલે સર ભવતનું છે ને? અમૂળ ભવત, પણ એને સ્ત્રીલિંગ ભવતી બનાવી છે, બરાબર? હા, પ્રથમા વિભક્તિ એક વચનનું રૂપ છે, ભવત્ય હા, ચોથા એ પણ સ્ત્રીલિંગનું છે, પ્રથમા વિભક્તિ બહુવચનનું રૂપ છે, દ્વિવચન શું? ભવત શું સર? ભવતી એકવચન, એકવચન, દ્વિવચન, બહુવચન, બોલી જાઓ પાંચમા ક્રમાંક। ભવત્યો ભવત્યઃ, ભવત્યઃ જાનંતિ વા, આવામ ન જાની વહ, આવામ એ અસ્મદનું છે, અસ્મદનું પ્રથમા વિભક્તિ દ્વિવચનનું રૂપ છે, એટલે અહમ આવામ વયમ, તો આવામ ન જાની વહ, એતે બાલિકે જાનીતઃ, એતે બાલિકે એટલે બાલિકે એ દ્વિવચનનું ઓળખાવો, એ તે ઓળખાવો, રૂપ છે। એ તે ઓળખાવો, એ તે ઓળખાવો। એશા એતે એતાહા એટલે સ્ત્રીલિંગનું પ્રથમા વિભક્તિ દ્વિવચનનું રૂપ છે, પુનઃ આઠમા અષ્ટમ। એતે બાલકાહ જાનંતિ, પુલ્લિંગનું પ્રથમા વિભક્તિ બહુવચનનું રૂપ છે, મૂળ મૂળ પદ, મૂળ શબ્દ। એતત બંનેમાં એતે છે, પણ બંનેમાં રૂપો બાલિકે જે, સ્ત્રીલિંગ બાલિકે છે એમાં દ્વિવચન છે, અને બાલકાહ છે ત્યાં બહુવચન છે। હા, એશા એતે એતાહા અને એશઃ એતૌ એતે, બાલિકા, બાલિકા એ સ્ત્રીલિંગ છે અને બહુવચન પ્રથમા વિભક્તિ બહુવચન છે એટલે હા દ્વિવચન, બાલિકા જાનંતિ, બાલિકા, બાલકૌ એ પુલ્લિંગમાં પ્રથમા વિભક્તિ દ્વિવચનનું રૂપ છે, બાલકૌ જાનીતઃ, રમા રમા એ આવડે, પ્રથમા યુવા વિભક્તિ એક આવડે, વચનનું છે, યુવા, મોહન એ પણ પ્રથમા વિભક્તિ એક વચનનું છે, યુવામ એ પ્રથમ યુષ્મદનું પ્રથમા વિભક્તિ દ્વિવચનનું રૂપ છે, યુવામ જાનીતઃ, ભવાન એ પુલ્લિંગમાં છે અને પ્રથમા વિભક્તિ એક વચનનું રૂપ છે, વયમ આવી ગયું। ભવાન ભવંતૌ અને ભવંતઃ। વયમ આવી ગયું, એતે પણ આવી હા ગયું, સર, આવી ગયું છે, વયમ છે એ યુષ્મ અરે અસ્મદનું છે, પ્રથમા વિભક્તિ બહુવચનનું છે, આહા એતે બાલકાહ એ પણ સર આવી ગયું છે, આહા તાહા સા તે તાહા સ્ત્રીલિંગમાં છે અને પ્રથમા વિભક્તિ બહુવચનનું છે, મૂળ કોનું તદનું છે, અત્યવ ભવત્યો એ પ્રથમા વિભક્તિ સ્ત્રીલિંગનું છે અને પ્રથમા વિભક્તિ દ્વિવચનનું રૂપ છે, એસા એશા એ પ્રથમા સ્ત્રીલિંગ પ્રથમા વિભક્તિ એક વચનનું છે, પમ ત્વમ એ યુષ્મદનું પ્રથમા વિભક્તિ એક વચન છે, પરિત્વમ
युष्मद नु प्रथमा विभक्ति एक वचन, वयम अहियाँ अस्मद नु प्रथमा विभक्ति बहुवचन, अवत्य वावी गई भवत्यो गई स्त्रीलिंग मां प्रथमा विभक्ति द्विवचन। सा आवी गई किम आवी गई ने तव आवी गई कोई बाकी रह्यु नहीं बराबर नथी। छे। हवे झड़प थी बोली जाओ पीना पछी पास दरेक नो नंबर लऊं छु झड़प थी बच्चे पछी अटवावानु नहीं विचारवानु नहीं। हां सर आ बधु फरी 28 28 थी। हाँ, वयम जानी महो ते बालका न जानन्ति किम यूयम जानी थ भवती किम किम जानाति भवत्यह जानन्ति वा आवाम न जानी वह एते बालिके जानन्ति ये एते बाली बालका इतने बाली के एते बालिके जानीतः एते बालकाः जानन्ति बालिकाः जानन्ति बालकौ जानीतः रमा जानाति मोहनः जानाति युवां जानीतः भवान् जानाति वयं किञ्चित् अपि न जानीमः एते बालकाः सर्वं जानन्ति ताः बालिकाः अपि सर्वं जानन्ति भवत्यौ किं जानीतः एषा मां जानाति त्वं तान् जानासि त्वम् अस्मान् न जानासि वयं युष्मान् जानीमः भवत्यौ जानीतः एताः तान् जानन्ति वयं त्वां जानीमः सा मां सम्यक् जानाति किं भवन्तः अस्मान् जानन्ति तौ तां जानीतः। जिज्ञासा झड़प थे डिस्टर्ब ना करता। हाँ जी महोदय। वयम जानी मह ते बालका न जानन्ति किम यूयम जानी थह भवती किम किम जानी जानन्ति भवती भवती किम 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 जानीति जानाति भवत्यह भवत्यह जानन्ति वा आवाम न जानी वह एते बालिके जानीतः एते बालिकाः जानन्ति एते बालिक बालिकाः जान एते एते बालका बालिके सर एते बालिके क्या गयु देखा आठ तू उन उन तो वो खोई बिल्कुल बीमार थई गई थी सर हूँ 2 दिवस थी अहम सम्यक नास्ति वा एते क्या गयु आठ एते बालिकाः जानन्ति छोड़ो बालिकाः जानीतः बालिका हा बालिकाः जानीतः हैं वाली कहा बालिकाः जानन्ति बाली जानाति आवसे सरामो क्या कहा मालूम है जानती बालिकाः जानन्ति बालकौ जानीतः रमा जानाति मोहन जानाति युवाम युवाम जानी युवाम जानीतः भवान भवान जानाति वयम किंचित अपि न जानी मह जान वयम किंचित अपि न जानी मह एते बालिका सर्वम जानन्ति अरे ताहा अरे बालिका अपि सर्वम जानी एते बालिका सर्वम जानन्ति बालिका दिखाई छे के बालका दिखाई छे अरे तो आंखें सुनिए एते बालका सर्वम जानन्ति ताहा बालिका अपि सर्वम जानन्ति भवत्यो भवत्यो किम जानीतः एषा एषा माम तान जानाति त्वम तान जानासि त्वम असा न जानासि सुलक्ष्य वयम युष्मान जानी मह भवत्यो जान जानन्ति अवत्यौ भवत्यो जान सर सुही जानी
जानी मह भवत्यौ जानी तह आवशे सर हम जानी तह आवशे આગળ ત્યો આગળ એસા એતાહા મુકતું હતે હા વયમ શીખરા જન્મ તે બાલકા ન જાનંતી કિમ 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 યુયમ જાની જાની અરે કિમ યુયમ જાની થ भवती किम किम जानाति भवत्यः जानन्ति वा आवाम आवाम जानीवः आवाम न जानी वह जानीवः एते बालिके जानीतः एते बालकाः जानन्ति बालिका बालिकाः जानन्ति बालकौ जानीतः रमा जानाति मोहनः जानाति युवाम जानीतः भवान जानाति वयम किंचित अपि न जानीमः इति बालकाः सर्वं जानन्ति ताः बालिकाः अपि सर्वं जानन्ति भवत्यौ किं जानीतः एषा माम जानाति त्वं तान जानासि त्वं अस्मान् न जानासि वयं युष्मान् जानीमः भवत्यौ जानीतः एताः तान् जानासि जानाति वयं एताः तान् जानन्ति जानीतः वयं त्वाम् जानीमः सा मां सम्यक् जानाति किं भवन्तः अस्मान् जानाति किं भवन्तः अस्मान् जानन्ति अनेक अस्ति तौ ताम जानीतः रक्षा शीघ्रम् हाँ सर वयम जानीमः ते बालकाः न जानन्ति किम यूयम जानीथ भवति किम किम जानाति भवत्यः जानीतः वा आवाम न भवत्यः जानीतः वा भवत्यौ भवत्यः ना खबर पड़ेगी बहुवचन से भवत्यः जानन्ति वा आवाम न जानीवः एते बालिके जानाति ना एते बालिके बालिका जानी बालिके एषा ते जानी तो आगे बोलो एते बालकाः जानी तो एते बालिका बालकः बालकौ बालकः जाने तो आपसे कि तो आपसे सर बालकः बालकौ बालकः जानन्ति बालकाः बालकाः जानन्ति बालकौ बालिका जानी तो बालिका आओ बालिकाः जानन्ति बालकौ जानीतः रमा जानाति मोहनः जानाति युवां जानीतः
भवान जानाति वयम् किंचित् अपि न जानीमः एते बालकाः सर्वं जानन्ति ताः बालिकाः सर्वं अपि जानन्ति भवत्यौ ताहा बालिकाः ताः बालिकाः अपि सर्वं जानन्ति अपी केम खाई जाओ जाओ। भवत्यौ किं जानीतः एषा मां जानाति त्वं तान् जानासि त्वम् अस्मान् जानाति तो आसमान जानासि त्वम् अस्मान् जानासि कम न न आसमान जानासि न रही गयो सर त्वम् अस्मान् न जानासि वयम् युष्मान् जानीम महा भवत्यौ जानीतः एताः तान् जानन्ति वयं त्वां जानीमः सा मां सम्यक् जानाति किं भवन्तः अस्मान् जानन्ति तौ तां जानी तह अनन्तरं क्रियापदं क्रूधातु क्रूधातोः रूपाणि ज्ञाधातु अनन्तरं क्रूधातोः रूपाणि करोति कुरुतः कुर्वन्ति करोषि कुरुथः कुरुथ करोमि कुर्वः कुर्मः। डुक्रु ये धातु मूल तो ये अपने अहियाँ नहीं जोइए त्या जोईशु। क्रु धातु करवु विना सह करोति तौ कुरुतः ते कुर्वन्ति त्वं करोषि युवां कुरुतः यूयं कुरुतः अहं करोमि आवां कुर्वः वयं कुर्मः ठीक सा जी महोदय सह करोति तौ कुर कर मन तो देखा तो नहीं सर आंखे होते सह करोति तौ कुरुतः ते कुर्वन्ति त्वं करोषि युवां कुरुतः यूयं कुरुतः अहं करोमि आवां कुर्वः वयं कुर्मः रक्षा हाँ सर सह करोति तौ कुरुतः ते कुर्वन्ति त्वं करोषि युवां कुरुतः यूयं कुरुतः अहं करोमि आवां कुर्वः वयं कुर्मः पीना हाँ सर सा ध्यानं करोति ते अध्यापनं न कुर्वन्ति त्वं शयनं करोषि भवन्तः मननं कुर्वन्ति युवां पाकं कुरुतः भवन्तौ पालनं कुरुतः किं यूयं स्वच्छतां कुरुतः आवां मार्जनं कुर्वः तौ भोजनं कुरुतः त्वं रोदनं करोषि भवती प्रक्षालनं करोति एतौ भजनं कुरुतः किं भवत्यौ कार्यं कुरुतः ताः किं कुर्वन्ति आवां किं कुर्वः वयं न कुर्मः भवत्यः बोधनं कुर्वन्ति ते छात्रे किमपि कुरुतः ना सह सह तो ते छात्रे किमपि कुर्वन्ति सा किं
छात्रे। छात्रा, हाँ सर, ते छात्रे किमपि कुरुतः, सा किम किम कुर्वन्ति, न सा किम किम करोति, किम यूयम स्वकार्यम कुरुथ ताहा चिंतनम कुर्वन्ति, भवन्तौ शयनम कुरुतः, एतौ अध्ययनम कुरुतः, वैद्याः चिकित्सां कुर्वन्ति, मूर्खौ निंदनम कुरुतः, बालः रोदनं करोति। भवति सा ध्यानं करोति, ते अध्यापनं कुर्वन्ति, त्वं शयनं करोषि, भवन्तः मननं कुर्वन्ति, युवां पाकं करोषि, युवां भवन्तौ पालक युवां पाकम्। युवां पाकं कुरुतः, भवन्तौ पालनं कुरुतः, भवन्तौ पालनम्। कुरुतः कुरुतः मत्तो कहे कुरुतः, किं यूयं स्वच्छतां, किं यूयं स्वच्छतां कुरुत्व आवां मार्जनं कुर्वः, तौ भोजनं कुरुतः, त्वं रोदनं करोषि, भवती प्रक्षालनं करोति, एतौ भजनं कुरुतः, एतौ भजनम् एतौ भजनं कुरुतः पुरुतः, किं किं भवत्यौ कार्यं पुरुतः, ताहा किं कुर्वन्ति, आवां किं कुर्वः, वयं किं कुर्मः, भैया वयं न कुर्मः, भवत्यः बोधनं कुर्वन्ति, ते छात्रे किमपि कुरुतः, सा किं किं कुरुतः, अरे सा किं किं करोति, किं यूयं स्वकार्यं कुरुतः, ताः चिन्तनं कुर्वन्ति, भवन्तौ शयनं कुरुतः, एतौ अध्ययनं भवन्तौ शयनम्। कुर्वन्ति, भवन्तौ शयनम्। भवन्तौ भवन्तौ कुरुतः, परे भवन्तौ शयनम् पुरुतः आवे न, अग्रे। एतौ अध्ययनं कुरुतः, वैद्याः चिकित्सां कुर्वन्ति, मूर्खौ निंदनं कुरुतः, बालः रोदनं करोति। अग्रे अस्ति, दक्षा हाँ अग्रे अस्ति दक्षा। सा ध्यानं करोति, ते अध्यापनं, सर पुल्लिंग स्त्रीलिंग, ते अध्यापनम् न सा सह तौ ते। ते अध्यापनं न कुर्वन्ति, मैंने द्विवचन त्वं होय तो तो सा पुरुतः अग्रे पुल्लिंग। हाँ तृतीयम्। हाँ, त्वं शयनं करोति, भवन्तः त्वं शयनम् करोषि, ना हाँ करोषि छे, त्वं शयनं करोषि,
भवन्तः मननं कुर्वन्ति, युवां पाकं कुरुथ न कुरुतः, भवन्तौ पालनं कुरुतः, किं यूयं स्वच्छतां कुरुतः, यूयम स्वच्छताम यूयम यूयं कुरुतः, नगरे किं यूयं स्वच्छतां कुरुतः, आवां मार्जनं कुर्मः न आवा कुर्वः, आवां मार्जनं कुर्वः, तौ भोजनं कुरुतः, त्वं रोदनं करोषि, भवती प्रक्षालनं करोति, एतौ भोजनं कुरुतः, किं भवत्यौ कार्यं कुरुतः, ताः किं कुर्वन्ति, आवां किं कुर्वः, वयं न जान कुर्मः वयं न कुर्मः कुर्मः भवत्याः बोधनं कुर करो कुर्वन्ति सर। हाँ ते छात्रे किमपि कुर्वन्ति, ते छात्रे छात्रा छात्रे स्त्रीलिंग हाँ ते छात्रे किमपि कुरुतः, सा किं करोति, किं यूयं स्वकार्यं करोति, ताः किम यूयम किं यूयं स्वकार्यं कुरुथ, ताः चिन्तनं कुर्वन्ति, भवन्तौ शयनं कुर्वन्ति भवन्तौ शयनम् कुरुतः, भवन्तौ शयनं कुरुतः, एतौ अध्ययनं कुरुतः सर, कुरुतः आपसे वैद्याः चिकित्सां वैद्यः वैद्यौ वैद्याः कुर्वन्ति, वैद्याः चिकित्सां कुर्वन्ति, मूर्खौ निन्दनं कुरुतः, बालः रोदनं करोति, पिना शीघ्रं शीघ्रं पुनः एकवारम् सा ध्यानं करोति, ते अध्यापनं न कुर्वन्ति, त्वं शयनं करोषि, भवन्तः मननं कुर्वन्ति, युवां पाकं कुरुतः, भवन्तौ पालनं कुरुतः, किं यूयं स्वच्छतां कुरुतः, आवां मार्जनं कुर्वः, तौ भोजनं कुरुतः, त्वं रोदनं करोषि, भवती प्रक्षालनं करोति, एतौ भजनं कुरुतः, किं भवत्यौ कार्यं कुरुतः, ताः किं कुर्वन्ति, आवां किं कुर्वः, वयं न कुर्मः, भवत्यः बोधनं कुर्वन्ति, ते किमपि कुरुतः, सा किं किं करोति, किं यूयं स्वकार्यं कुरुथ, ताः चिन्तनं कुर्वन्ति, भवन्तौ शयनं कुरुतः, एतौ अध्ययनं कुरुतः, वैद्याः चिकित्सां कुर्वन्ति, मूर्खौ निन्दनं कुरुतः, बालः रोदनं करोति। भवती वाक्यं वदतु सा ध्यानं करोति, ते अध्यापनं कुर्वन्ति, त्वं शयनं करोषि, भवन्
भवन्तः मननम् कुरुतः युवां पाकं कुरुतः भवन् भवन्तः मननम् भवतः भवन्तः मननं कुरुत भवन्तं मननं भवन्तः कुरुतः नया कुर्वन्ति भवतः भवन्तौ हा कुर्वन्ति भवन्तः मननं कुर्वन्ति युवां पाकं कुरुत भवन्तौ पालनं कुरुतः किं यूयं स्वच्छतां कुरुतः आवां भोजनं कुर्वः तौ भोजनं कुरुतः त्वं रोटिकां कोई ने बोलो जरा वाक्यों क्या थी क्या जाए छे तो ऊपर ना शब्द नीचे ना शब्द ऊपर नहीं तौ भोजनं कुरुतः त्वं रोदनं करोसि भवती प्रक्षालनं करोति एतव भजनम कुरुतः किं भवत्यौ कार्यं कुरुतः ताहा किं कुर्वन्ति आवां किं कुर्वः वयं न कुर्मः भवत्यः बोधनं कुर्वन्ति ते छात्रे किमपि कुर्वन् कुरुतः सा किं किं करोति यूयं किं यूयं स्वकार्यं कुरुतः ताः चिन्तनं कुर्वन्ति भवन्तौ भवन्तौ शयनं कुरुतः एतौ अध्ययनं कुरुतः वैद्याः चिकित्सां कुर्वन्ति मूर्खाः अरे मूर्खौ निन्दनं कुरुतः बालः रोदनं करोति સ્વસ્તિક ને વારો આપીએ બોલવા માટે સા ધ્યાનમ કરોતિ તે અધ્યાપનમ न कुर्वन्ति त्वं शयनं करोषि भवन्तः मननं कुर्वन्ति युवां पाकं कुरुतः भवन्तौ पालनं कुरुतः किं यूयं स्वच्छतां करोषि आवां किं यूयं किं यूयं किं यूयं स्वच्छतां कुरुथ आवां मार्जनं करो न कुर्वः तौ भोजनं कुरुतः त्वं रोदनं करोषि भवती प्रक्षालनं करोति एतौ भोजनं कुरुतः किं भवत्यौ कार्यं कुरुतः ताहा किं कुर्वन्ति आवां किं कुर्वः वयं किं करो न कुर्मः किं न न न न वयं न कुर्मः भवत्यः बोधनं कुर्वन्ति ते छात्रे किम् अपि ते छात्रे किम् अपि कुर्वन्ति ते छात्रे त्रिलिंग ते छात्रे किम् अपि कुरुतः सा किं किं करोति किं यूयं स्वकार्यं कुरुतः न कुरुतः ताहा चिन्तनं कुर्वन्ति भवत्यौ शयनं कुरुतः एतौ अध्ययनं कुरुतः वैद्याः चिकित्सां कुर्वन्ति मूर्खौ निन्दनं
रोदनम करोति। स्वस्तिक भणावे ए भणवू के हूँ भणावू ए भणवू नहीं पड़े। तरही समय अभवत अनंतरम श्वः पश्यामः। शुभ रात्रि। शुभ रात्रि। शुभ रात्रि। शुभ रात्रि।